प्रथमा कथा जन्मदिने आश्चर्यम् अद्य मम जन्मदिनम् अद्य अहम् दशवर्षीयः अस्मि अहम् आनन्दितः अस्मि अहम् प्रतिवर्षम् उन्नतः बृहञ्च भवामि मातामही मम प्रियतमं पायसं मां प्राशयति स्म पितामहः मह्यं क्रीडाफलकं कन्दुकं च अयच्छत् अग्रजा मह्यं अभिनन्दनपत्रं दत्तवती मम पितरौ माम् आलिङ्ग्य विचुम्ब्य जन्मदिनस्य शुभाशयान् वदतः स्म मम पितरौ किमर्थम् एतस्मिन् जन्मदिने पारितोषिकं न प्रयच्छतः इति अहं चिन्तितवान् परन्तु अहं पुस्तकस्यूतं गृहीत्वा विद्यालयं गन्तुं सिद्धः आसम् तदा पुस्तकस्यूते किञ्चित् कम्पनम् अभवत् अहं भीतः आसम् तत् किं सर्पः वा मूषिकः वा इति सन्देहेन यदा स्यूतम् अपश्यं तदा एव स्यूतात् तत् मम उपरि अकूर्दत् मम लेहनमपि करोति स्म किम् आश्चर्यम् एषः शुनकपोतः बहुवर्षेभ्यः पूर्वम् अहम् एकं शुनकं क्रीडनार्थं मम पितॄन् प्रार्थितवान् शुनकपोतस्य कण्ठे एकं पत्रम् आसीत् तस्मिन् एवं वाक्यं लिखितं प्रियेण मातापिता च अहं मम कुटुम्बम् अतीव स्निह्यामि अद्य प्रभृति एतेन शुनकेन सह अहं कन्दुकक्रीडनम् उद्यानभ्रमणमपि करोमि एतद्दिनं पूर्वतनजन्मदिनेभ्यः अत्युक्तम् अभवत्।